पाठस्य विवरणं। ते के? गजाधरः, तुन्दिलः, कालान्तकः, चार्वाकः। विविधवेशभूषाधारिणः चत्वारः बालकवयः मञ्चस्य उपरि उपविष्टाः सन्ति। चत्वारः बालकवयः सन्ति। कविशब्दस्य प्रथमा विभक्तिः कविः, कवि, कवयः इति। तत्र कवयः इति बहुवचनं। ते बालकवयः विविधवेशभूषाधारिणः सन्ति। विविधवेशभूषाधारिणः नाम भिन्नभिन्नप्रकारकाणि वस्त्राणि धृतवन्तः जनाः, अथवा तेषां वेशभूषायां वैविध्यम् अस्ति इत्यर्थः। विविधवेशभूषाधारिणः चत्वारः बालकवयः मञ्चस्य उपरि उपविष्टाः सन्ति। बालकवयः कुत्र उपविष्टाः सन्ति? बालकवयः मञ्चस्य उपरि उपविष्टाः सन्ति। मञ्चः नाम वेदिका इत्यर्थः। मञ्च इति पुल्लिङ्गशब्दस्य षष्ठी विभक्तिः मञ्चस्य, मञ्चयोः, मञ्चानाम् इति। मञ्चस्य एकवचनम्। उपविष्टाः इति बहुवचनम्। उपरि इति अव्ययपदम्। अधः श्रोतारः हास्यकविताश्रवणाय उत्सुकाः सन्ति, कोलाहलञ्च कुर्वन्ति। मञ्चस्य अधः के सन्ति? मञ्चस्य अधः श्रोतारः सन्ति। श्रोतारः नाम प्रेक्षकाः इत्यर्थः। श्रोत्र इति ऋकारान्तः शब्दः प्रथमा विभक्तिः श्रोता, श्रोतारौ, श्रोतारः इति। श्रोतारः बहुवचनं। श्रोतारः कीदृशाः सन्ति? श्रोतारः हास्यकविताश्रवणाय उत्सुकाः सन्ति। श्रवणाय, श्रवणार्थम् इत्यर्थः। उत्सुकाः, उत्साहिताः इत्यर्थः। उत्सुक शब्दस्य प्रथमा विभक्तिः उत्सुकः, उत्सुकौ, उत्सुकाः इति। उत्सुकाः इति बहुवचनम्। अधः श्रोतारः हास्यकविताश्रवणाय उत्सुकाः सन्ति, कोलाहलं च कुर्वन्ति। श्रोतारः किं कुर्वन्ति? श्रोतारः कोलाहलं कुर्वन्ति। कोलाहलः नाम शोर् इत्यर्थः। कोलाहलशब्दस्य द्वितीया विभक्ति एकवचनं कोलाहलम् इत्यर्थः इति। श्रोतारः किमर्थं कोलाहलं कुर्वन्ति? श्रोतारः कवितां श्रोतुम् इच्छन्ति। ते विलम्बं न सहन्ते, अतः ते कोलाहलं कुर्वन्ति। उपरि, अधः इत्येतद्वयम् अव्ययपदम्। सञ्चालकः अलं कोलाहलेन अद्य परं हर्षस्य अवसरः यत् अस्मिन् कविसम्मेलने काव्यहन्तारः कालयापकाश्च भारतस्य हास्यकविधुरन्धराः समागताः सन्ति। करतलध्वनिना वयम् एतेषां स्वागतं कुर्मः। कः वदति अलं कोलाहलेन इति? सञ्चालकः वदति अलं कोलाहलेन इति। कोलाहलः इति तृतीया विभक्तिः एकवचनं कोलाहलेन। सञ्चालकः यः सञ्चालनं करोति, सूत्रधारः। अद्य कस्य अवसरः अस्ति? अद्य परं हर्षस्य अवसरः अस्ति। परम् इति अव्ययपदम्। परम् अत्यधिकं हर्षस्य, प्रसन्नतायाः। सञ्चालकः अलं कोलाहलेन
अद्य परं हर्षस्य अवसरः यत् अस्मिन् कविसम्मेलने काव्यहन्तारः कालयापकाश्च भारतस्य हास्यकविधुरन्धराः समागताः सन्ति। एहि करतलध्वनिना वयम् एतेषां स्वागतं कुर्मः। किमर्थं परं हर्षस्य अवसरः अस्ति? अस्मिन् कविसम्मेलने काव्यहन्तारः कालयापकाश्च भारतस्य हास्यकविधुरन्धराः समागताः सन्ति। अतः परमहर्षस्य अवसरः अस्ति। काव्यहन्ता इति एकवचनं, काव्यहन्तारः इति बहुवचनं। काव्यहन्तारः नाम काव्यस्य विनाशकाः, कालयापकाश्च कालयापकाः च इति पदद्वयं, तत्र च इति अव्ययपदम्। कालयापकशब्दस्य प्रथमा विभक्तिः कालयापकः, कालयापकौ, कालयापकाः इति। तत्र कालयापकाः इति बहुवचनं। कालयापकाः नाम कालस्य यापनं ये कुर्वन्ति ते। सञ्चालकः अलं कोलाहलेन अद्य परं हर्षस्य अवसरः यत् अस्मिन् कविसम्मेलने काव्यहन्तारः कालयापकाश्च भारतस्य हास्यकविधुरन्धराः समागताः सन्ति। एहि करतलध्वनिना वयम् एतेषां स्वागतं कुर्मः। काव्यहन्तारः कालयापकाः च सञ्चालकेन व्यङ्ग्यरूपेण उक्तम् अस्ति। हास्यकविधुरन्धर शब्दस्य प्रथमा विभक्तिः हास्यकविधुरन्धरः, हास्यकविधुरन्धरौ, हास्यकविधुरन्धराः इति। तत्र हास्यकविधुरन्धराः इति बहुवचनं। हास्यकविधुरन्धराः नाम हास्यकविषु श्रेष्ठाः, समागताः। सम् उपसर्गपूर्वकं गम् धातुः क्तप्रत्ययः। समागताः नाम आगतवन्तः इत्यर्थः। अस्मिन् बालानां कविसम्मेलने भारतस्य हास्यकविषु श्रेष्ठाः आगतवन्तः सन्ति। एते न केवलं काव्यस्य विनाशकाः सन्ति, अपि तु समयवाहकाः अपि सन्ति। अस्मिन् वाक्ये काव्यहन्तारः काव्यविनाशकाः च इति पदं व्यङ्ग्यरूपेण उक्तम् अस्ति। एहि करतलध्वनिना वयम् एतेषां स्वागतं कुर्मः। एहि आगच्छ। करतलध्वनिना, करताडनेन। कृ धातोः उत्तमपुरुषः करोमि, कुर्वः, कुर्मः। स्वागतं कुर्मः इत्यत्र कुर्मः इति उत्तमपुरुषस्य बहुवचनं। वयं सर्वे करताडनेन एतेषाम् अभिवादनं कुर्मः इत्यर्थः। ध्वनिशब्दस्य तृतीया विभक्तिः ध्वनिना, ध्वनिभ्यां, ध्वनिभिः इति। ध्वनिना इति एकवचनम्। एहि करतलध्वनिना वयम् एतेषां स्वागतं कुर्मः। सञ्चालकः कोलाहलः मास्तु, अद्य बहु प्रसन्नतायाः क्षणमस्ति। अस्मिन् कविसम्मेलने काव्यविनाशकाः, समययापकाः च भारतदेशस्य हास्यकविश्रेष्ठाः आगतवन्तः सन्ति। आगच्छ। करताडनेन वयम् एतेषां स्वागतं कुर्मः। गजाधरः सर्वेभ्यः अरसिकेभ्यः नमो नमः। प्रथमं तावत् अहम् आधुनिकं वैद्यम् उद्दिश्य स्वकीयं काव्यं श्रावयामि। सर्वेभ्यः अरसिकेभ्यः नमः नमः। सर्वेभ्योरसिकेभ्यः, सर्वेभ्यो अरसिकेभ्यः नमो नमः। गजाधरः केभ्यः नमो नमः वदति? गजाधरः सर्वेभ्यः अरसिकेभ्यः नमो नमः वदति। सर्वेभ्योरसिकेभ्यः, सर्वेभ्यः इति
चतुर्थी विभक्तिः। अरसिकेभ्यः इत्यपि चतुर्थी विभक्तिः। सर्वेभ्यः इति विशेषणम्, अरसिकेभ्यः इति विशेष्यम्। सर्वेभ्यः अरसिकेभ्यः सर्वेषां नीरसजनानां कृते इत्यर्थः। गजाधरः प्रथमं कम् उद्दिश्य स्वकीयं काव्यं श्रावयति? गजाधरः प्रथमम् आधुनिकं वैद्यम् उद्दिश्य स्वकीयं काव्यं श्रावयति। आधुनिकं वैद्यम्, आधुनिकम् इति द्वितीया विभक्तिः, वैद्यम् इति द्वितीया विभक्तिः। अत्र आधुनिकम् इति विशेषणं, वैद्यम् इति विशेष्यं। स्वकीयं काव्यं, स्वस्य कविताम्। वैद्यराज नमस्तुभ्यं यमराज सहोदर, यमस्तु हरति प्राणान् वैद्यः प्राणान् धनानि च। श्लोकस्य पदविभागः। वैद्यराज नमः तुभ्यं यमराज सहोदर, यमः तु हरति वैद्यः प्राणान् धनानि च। श्लोके विद्यमान शब्दानाम् अन्वयः। हे इति अध्याहारः। यमराज सहोदर वैद्यराज तुभ्यं नमः। यमः तु प्राणान् हरति, परन्तु इति अध्याहारः। वैद्यः प्राणान् धनानि च हरति इति श्लोकस्य अन्वयः। हे यमराज सहोदर वैद्यराज तुभ्यं नमः। यमः तु प्राणान् हरति, वैद्यः प्राणान् धनानि च हरति इति श्लोके वाक्यत्रयं वर्तते। वैद्यराज इति विशेषणं, यमराजसहोदर इति क्षम्यतां, वैद्यराज इति विशेष्यं, यमराजसहोदरः इति विशेषणम्। यमराजसहोदरः वैद्यराज संबोधनम्। यमराजसहोदर वैद्यराज संबोधनम्। सहोदरः इत्युक्तौ भ्राता इत्यर्थः। तुभ्यं तव कृते, नमः नमस्कारः।